ॐ प्रणम्य देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन् नित्यम् आयुष्कामातसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजभक्त्रं चतुरथकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टकं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि दृशन्ध्यं यः पठेन्नरः न च विघ्नवयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते विद्यां धनार्थे लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद् गणपतिस्तोत्रं षड्भिर्माशैः फलं लभेत् संवत्सरेण सिद्धिं च लभतेनादृशंसयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्व गणेशस्य प्रसादतः श्रीनारदपुराणे सङ्कटनाशनं गणेशस्तोत्रं विश्रामः